नमस्कारः आचार्य। हरि ओम। हरे कृष्ण। श्रोतुमर्हति? श्रूयते वा? श्रूयते आचार्य। श्रूयते। इदानीम् अन्न अनन्तरं त्रिविक्रमः वर्तते वा? इदानीं पश्यामि, प्रायः आगच्छति। यतः यदि त्रिविक्रमः भवति तर्हि शीघ्रेण कर्तुं किञ्चित् शक्यते। इतः परं किञ्चित् शीघ्रं गच्छामः। आमाम्। तत्र हल् सन्धि प्रकाराणां इदानीं कः? इदानीं किं सूत्रं? मोराजि समः क्वौ। ओके, मोराजि समः क्वौ। तद्वा? आम् आम्। वयं किं हल् सन्धि समाप्य विसर्गसन्धिमपि समाप्य तत् प्रकाराणां समापयामः वा? ओके, समीचीनं कुर्मः। इदानीम् एवमपि कर्तुं शक्यते। अन्न मध्ये मध्ये यदि आलस्यं भवति, आलस्यं नाम जामितादोषः इति उच्यते। यदि भवति तर्हि किञ्चित् अन्यदपि कुर्मः। किं छन्दशास्त्रमपि कुर्मः, किञ्चित् एकवारं मध्ये यदि। आं, परन्तु छन्दशास्त्रं यदि कुर्मः, भवान् पूर्वं वक्तुम् अर्हति किमर्थं त्रिविक्रम पद्मावती च आगन्तुं। किमर्थं मह्यं तत् छन्दशास्त्रम् आवश्यकता नास्ति, परन्तु यदि भवान् वदति अहं ग्रुप् मध्ये लिखामि, कृपया आगच्छन्तु ये इच्छन्ति छन्दशास्त्रं तत्र। नैव सुखम् अस्ति, अत्यन्तं सुलभं वर्तते। भवती अपि तत् पठितुं शक्नोति। किञ्चिदिव, तावत् बहु नास्ति। 5 दिनेषु तत् समाप्तं गच्छति, तावदेव, अधिकं नास्ति। यदि एकस्य परिचयः अस्माकं भवति, अनन्तरम् अत्यन्तं सुलभं, तावदेव। तत् आरम्भे तेषां ज्ञातं किञ्चित्, त्रिविक्रमस्य तथा पद्मावती इत्यस्य जनस्य। इदानीम् अन्यत् सूत्रं किं भोः? अनुस्वारस्य ईपरसवर्णः अभूत्, वापदान्तस्य अभूत्, मोराजि समः क्वौ इति वर्तते। क्विबन्ते राजतौ परे समः मस्य महा एव स्यात्। इदानीम् अनुस्वारः आगच्छति इति पूर्वस्मिन् सूत्रे उक्तम्, तद् अपवादत्वेन इदानीम् उच्यते। यद्यपि सम्राट् इति वर्तते, राट् नाम राजा इत्यर्थः, राट् राजौ राजः इति शब्दः। एवञ्च सम् प्लस् राट् इति स्थिते मस्य मकारस्य यद्यपि अनुस्वारः भवितुम् अर्हति, कुतः? अनुस्वारस्य आवश्यकता वर्तते, अत्र आगन्तुम् अत्र अवकाशो वर्तते। अनुस्वारः हल् परे वर्तते, अतः सम् इत्यत्र मकारस्य अनुस्वारः स्यात्, परन्तु तत् बाधित्वा किमुच्यते? नैव मकारस्य मकारः एव स्यात्, न पुनः अनुस्वारः भवति। अतः तत्र कदा भवति?
राजतौ परे केवलम् एवम् इति उच्यते। क्विबन्ते विप्रत्ययान्ते राजतौ परे। राजतौ परे इत्यस्य अर्थः कः? राजतौ मीन्स् राजृदीप्तौ इति धातुः। राजृदीप्तौ राजति राजतः राजन्ति इति परस्मैपदी मध्ये वर्तते। उभयपदी मध्ये सः धातुः वर्तते। राजते राजेते राजन्ते इत्यपि वर्तते। राजति राजतः राजन्ति इति वर्तते। एवञ्च राजृदीप्तौ इति धातोः यदि धातुः यदि परे भवति तदानीं समः मस्य किं भवति? मकारः एव आगच्छति। अतः किं भवति? सम्राट् सम्राट् तथैव तत्र अनुस्वारः न आगच्छति। अनुस्वारस्य आवश्यकता नास्ति इति उच्यते। सम्राट् नाम किं? चक्रवर्ती इत्यर्थः। इदानीम् अत्र मकारः कुतः? मकारस्य विधानम् अनुस्वारनिवृत्त्यर्थम् इति लिखितम्। अत्र मकारः कुतः आगतः? यद्यपि हरि ओम् यद्यपि यदि विकल्पः भवति तर्हि मकारोपि आगच्छति, अनुस्वारोपि आगच्छति। एवञ्च अनुस्वारस्य रूपमपि सिद्ध्यते। मकारस्य मकाररूपमपि सिद्ध्यति किल? एवञ्चेत् मकाररूपमपि सिद्ध्यति, अनुस्वारोपि सिद्ध्यते। अतः कुतः एतत् सूत्रं नाम नैव अस्माकं विकल्परूपेणापि अनुस्वारः न अभिलषितः। अनुस्वारः कदापि न भवेत्, नित्यं मकारः एव भवेत् इति दृष्ट्या मस्य स्थाने पुनः मकारः आगच्छति इति उक्तम्। ज्ञातं वा? यतः विकल्पेन यदि आगच्छति तर्हि मकार रूपमपि सिद्ध्यति किल अस्माकम् इति चेत् अनुस्वार रूपम् अस्माकम् अनपेक्षितम्। अतः तद्रूपं न इच्छामः वयम्। अतः केवलं मकार रूपमेव इच्छामः इति दृष्ट्या समः मस्य मकारः एव स्यात् इति पुनः अत्र उक्तम्। समः इत्यस्य अर्थः सम् इति उपसर्गः भवति। उपसर्गः, परन्तु तत्र क्विबान्ते राजतौ परे क्विप् प्रत्ययान्त राजधातौ परे सति राट् इत्यत्र क्विप् प्रत्ययः भवति। अतः क्विप् प्रत्ययान्त राजृदीप्तौ इति राजशब्दे परे तदानीं मस्य मकारः। एवञ्च किं भवति? एतत् सूत्रम् इदानीम् एकस्यैव रूपस्य सिद्ध्यर्थम् एकं सूत्रं प्रयुक्तम्। ज्ञातं वा? केवलं सम्राट् इति सम्राट्। कुतः एवं कृतम्? एकस्य रूपस्य सिद्ध्यर्थम् एकं सूत्रम् अत्र निक्षिप्तम्। एवं किल? कुतः एवं कृतं? कुतः एवं कृतं नाम सः सम्राट् किल, चक्रवर्ती किल, चक्रवर्तिनः गौरवं देयम्। परन्तु पनिनि सर्वदा पनिनिना किमपि न त्यक्तं। यदि एकमेव किं सूत्रं कर्तुम् आवश्यकता अस्ति। नैव पाणिनिना रचितम् अस्ति, परन्तु मोराजी समः क्वौ इति तत्र राजृदीप्तौ इत्येव धातुः भवति। तत् सर्वमपि तेनैव लिखितम् अस्ति। अतः एतदर्थमेव पाणिनिना लिखितं। कदाचिदेवं भवति एकस्य रूपस्य सिद्ध्यर्थमेव एकं सूत्रं रचितं स्यात्, तदा भवति, न भवति इति न। यतः किं भवति, लोके तादृशप्रयोगः सिद्धः वर्तते, तस्य कथमपि समीकरणम् अस्माभिः करणीयं भवति।
अन्या गतिः न उपलभ्यते यदा तदा नूतनं सूत्रम् एकम् आवश्यकं भवति इति दृष्ट्या एवं सूत्रं लिखितं तेन। तथा भवति कदाचित् किमपि कर्तुं न शक्यते। एक मिनिट। हेलो, हरि ओम। ಹೌದು, ಹಲೋ ಹೇಳಿ ಬೇಗ. ಹೌದು ಹೌದು, ಏನು ಮಾಡಿಲ್ಲ. ಇಲ್ಲ ಮಾಡಿಲ್ಲ. ಇಲ್ಲ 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 ಬೇಡ, ಇಲ್ಲ ಕ್ಯಾನ್ಸಲ್ ಮಾಡ್ಬಿಡಿ ಮೇಡಮ್. ಅದನ್ನ ಯಾರು ನಾವಿರೋ ಸಿಗೋದಿಲ್ಲ, ಅದಕ್ಕೋಸ್ಕರ ಇನ್ನ ಅವರು ಅಲ್ಲ 21ನೇ ತಾರೀಕಿಗೆ ಬಂದ್ಬಿಡುತ್ತೆ ಅಂತ ಹೇಳಿದ್ರು, ಬರಲಿಲ್ಲ, ಅದಕ್ಕೋಸ್ಕರ. ಹೌದು ಮೇಡಮ್. ಇಲ್ಲ ಇಲ್ಲ ಬೇಡ, ಆಗಲ್ಲ ಮೇಡಮ್. ಯಾಕಂದ್ರೆ ಅದು ಆಗೋಯ್ತು, ಯಾರಿಗೋ ಕೊಡೋಕ್ಕೋಸ್ಕರ ತರಿಸಿದ್ದು. ಅವರು ಹೊಟ್ಟೆ ಹೋಗ್ಬಿಟ್ರು, ಊರಿಗೆ ಹೊಟ್ಟೋದ್ರು. ಓಕೆ, ಥ್ಯಾಂಕ್ ಯು ಮೇಡಮ್, ಕ್ಯಾನ್ಸಲ್ ಮಾಡಿಬಿಡಿ. ಫೈನ್ ಮೇಡಮ್, ಬನ್ನಿ. हे मपरेव इति अन्यत् सूत्रं वर्तते अत्र. हे मपरेव तत्र सम्राट् इत्यस्य चक्रवर्ती इत्यर्थः. मपरे हकारे यस्य हकारस्य अनन्तरं मकारः भवति तत् किं भवति? हकारस्य अनन्तरं मकारः, सः तत् किमुच्यते? हे मपरे. तत्र मकारस्य परे मपरे हकारे एवञ्च हकार अनन्तरं यदि मकारः भवति तर्हि तस्य मकारस्यापि मकारः वक्तव्यः. किं मलायति, किं मलायति इति रूपद्वयम् अत्र सिद्ध्यति. मपरे हकारे तत्र किम् इत्यत्र मकारः वर्तते, तस्य मकारस्य अनुस्वारः यदि भवति, विकल्पः इति उक्तम् अत्र, अतः किम् इति भवति. अथवा किं भवति, किं मलयति इति रूपद्वयम् अत्र सिद्ध्यति. मलयति इत्यस्य अर्थः कः? चालयति इत्यर्थः. मलयति, वाहनं वाहनं मलयति. देवदत्तः वाहनं मलयति, अर्थात् मलसञ्चलने इति धातुः चालयति इत्यर्थः. समीचीनं वा? अत्र इदानीं यवलपरे यवला वा तदपि उक्त्वा अनन्तरं विचारयामः. यवलपरे हकारे या यकारः वकारः लकारः यदि तस्य परे यदि हकारः यवलपरे हकारे अर्थात् यवलाः वा तत्र पुनः यकार वकार लकाराः विकल्पेन भवन्ति इति. यवलपरे हकारे अर्थात् हकारस्य परे यदि यकारः वकारः लकारः भवति तर्हि किं भवति इति अत्र उच्यते. किं भवति? यवलाः एव आगमिष्यन्ति इति उक्तम् अत्र. किंह्यः किंह्यः क्यूह्यः क्यूं हलयति किं हलयति किं ह्लादयति किं ह्लादयति इत्यादि रूपाणि अत्र लिखितानि सन्ति. तत्र किम् इति शब्दः किं ह्यः इति वर्तते. किं ह्यः इत्यत्र यवलपरे इत्यस्य अर्थः कः? यवलपरे इत्यस्य तदुक्तम् अस्माभिः. यवलपरे इत्यस्य यकार वकार लकाराः परे हकारात् परे भवेयुः इति उक्तम्. अतः अत्र ह्यः
ह्यः इत्यत्र हकारस्य परे यकारः वर्तते। अनन्तरं तत्र वर्तते तत्र किं भवति इति उक्तं। किम् इत्यत्र मकारस्य किं भवति इदानीं नाम विकल्पेन मकारस्य वा इति उक्तं। यकारः आगच्छति, वकारः आगच्छति, लकारः आगच्छति इति उक्तं। यदि यकारः आगच्छति तर्हि किं भवति? किं हः इति रूपं सिद्ध्यति। मकारः गच्छति, यकारः यद्यागच्छति, यतः ह्यः इत्यत्र यकारः एव वर्तते हकारात् परः, हकारात् परे, अतः पुनः अत्र मकारस्य यकारः इति भवति किं ह्यः इति रूपं सिद्ध्यति। तत्र अनुस्वारः भवति इति दृष्ट्या उपरि अनुस्वारस्य चिह्नमपि तत्र लक्तं। कुतः? अत्र पक्षे मोनुस्वारः इति वर्तते। मोनुस्वारः इति अस्माकं प्रधानं सूत्रम् आरम्भे एव लिखितं। मस्य अनुस्वारस्यात् इति लिखितम्। एवञ्च तेन सूत्रेण किं भवति? मकारस्य अनुस्वारः भवति। तत् सूत्रं पश्यतु। मोनुस्वारः इत्यत्र मान्तस्य पदस्य अनुस्वारः हलिपरे इति वर्तते। ह्यः इत्यत्र हकारः वर्तते, अतः हल्परे वर्तते। अतः मकारस्य किं भवति? अनुस्वारः भवति। अनुस्वारः कुतः भवति? अत्र यकारः विकल्पेन उक्तः। यदि यकारः न आगच्छति तर्हि अनुस्वारः भवति। किं ह्यः इति रूपं सिक्तम् इति अस्माभिः लिख्यते। अनन्तरं पुनः मकारस्य स्थाने तत्र स्थाने अन्तरतमः इति सूत्रं वर्तते। स्थाने अन्तरतमः इति। अतः स्थाने अन्तरतमः इति दृष्ट्या किं भवति? अत्र मकारस्य स्थाने अत्र सानुनासिकाः यवलाः ज्ञेयाः इति लिखितम्। अनुनासिक सहित यकार वकार लकाराः आगमिष्यन्ति इति अस्माकं ज्ञायते। अतः किं भवति? किं ह्यः इति विद्यमाने हकारस्य परे यदि यकारः भवति तदानीं किम् इत्यत्र मकारस्य यकारः आगच्छति। परन्तु यवलाः आगमिष्यन्ति आगच्छन्ति इति कथने तत्र सानुनासिकाः यकार वकार लकाराः आगच्छन्ति इत्यर्थः। अतः अनुनासिक सहित यकारः यद्यागच्छति तर्हि किं ह्यः इति रूपं सिद्ध्यति। किं ह्यः। ओके। यदि विकल्पः इति उक्तम्, अतः मोनुस्वारः इति सूत्रेण किं भवति? अनुस्वारः यदि भवति तर्हि किं ह्यः अभूत्। एवं एकम् उदाहरणं यकारस्य उदाहरणम् अस्माभिः दत्तं। पुनः अनन्तरं वकारस्य उदाहरणं क्यों फलयति इति रूपं वर्तते। उपरि लिखितं मलयति इति रूपं लिखितम्। अत्र फलयति इति रूपम् अत्र लिखितं वर्तते। मलयति फलयति बोथ आर हैविंग द सेम मीनिंग। अतः चालयति इत्येव अर्थः। फलयति मलयति इति रूपम्। एतद् कदाचित् अस्माकं पद्यानां रचनसन्दर्भे यद्यावश्यकं भवति तदानीम् एतद् उपयोक्तुं शक्यते। परन्तु सर्वदापि अस्माभिः एतद् आलोचनीयम्। अन्येषाम् अर्थज्ञानं सुलभतया यथा भवति तादृशरूपमेव लेखनीयम्। अन्येषां ज्ञानं न भवेत् इति दृष्ट्या यदि फलयति इति इदानीं भाषणसन्दर्भेपि कक्ष्यां सः चालयति। इदानीम् अन्ना रष्या मध्ये कक्ष्यां चालयति। तस्मिन् प्रसंगे अन्येषां ज्ञानं न भवेत् इति दृष्ट्या अन्ना रष्या मध्ये कक्ष्यां फलयति मलयति इति।
अनेन किं भवति यद्यपि अन्येषां ज्ञानं न भवति परन्तु अन्यः अर्थः रोचते तेषां मनसि तद् मास्तु अतः साक्षात् चालयति इत्येव वक्तव्यं सुलभं परन्तु धातुः वर्तते अतः तद्दृष्ट्या एतद् लिखितम् अस्माकम् अत्र उदाहरणार्थं तल्लिखितं तावदेव अतः किं हलयति किं हलयति किं ह्लादयति किं ह्लादयति ह्लादयति इत्यस्य अर्थः पुनः सुखयति इत्यर्थः व्याकरणस्य पाठनेन आचार्यः अस्मान् ह्लादयति सुखयति भागवतस्य पाठनेन आचार्यः अस्मान् ह्लादयति सुखयति इत्यर्थः समीचीनम् ओके अन्न ज्ञातम् मम एकः प्रश्नः अस्ति तत्र प्रायः अस्मात् एव सूत्रात् हे मा परे एव अस्माभिः किम् उक्तं ब्रह्मा गृह्णाति वयं किं वयं ब्रह्म न वदामः ब्रह्मा वदामः प्रायः ब्राह्मणः नैव तत्र किं भवति ब्रह्म इति उच्यते ब्रह्म Brahma also yes Brahma also we will use the word and we will pronounce Brahma and Brahma both okay but here it is not related to that one here that we are thinking about kim means where we will find the makara there that we are thinking about it this one only for makara only that brahma there is no another word in before or after okay not like that that there is a brahma somebody says brahma somebody says brahma yes परंतु उच्चारण अस्माकं विद्यापीठेपि इयं वार्ता बहुधा आसीत् पूर्वमपि अस्माकं परन्तु कदाचित् तत्र गुरूणाम् उच्चारसन्दर्भे ब्रह्मा इति वक्तुं शक्यते इत्येव उक्तं तत्र उभयतापि तत्र अवकाशः वर्तते इति परन्तु केचन वदन्ति स्म नैव ब्रह्मा इति न भवति भोः ब्रह्म इत्येव वक्तव्यम् इति वदन्ति स्म अतः केचन जनाः उपन्यासमध्ये ब्रह्म इत्येव वदन्ति स्म न ब्रह्म इति वदन्ति स्म ब्रह्म इत्येव हकारस्य अनन्तरं मकारः अनन्तरं किं भोः अनन्तरं ह्लादयति अभूत् किं ह्लादयति नपरे नः इति वर्तते नपरे नः नपरे हकारे पुनः नकारे नपरे हकारे हकारस्य परे हकारस्य परं यदि नकारः भवति तदानीं कथं तदानीं मस्य पुनः मकारस्य पुनः नकारः विकल्पेन आगच्छति अतः किं हनुते इति वर्तते किम् इत्यत्र मकारः वर्तते हनुते इत्यत्र हकारस्य अनन्तरं नकारः वर्तते अतः किम् इत्यत्र मकारस्य पुनः नकारः आगच्छति परन्तु विकल्पेन आगच्छति अतः किन् हनुते इति रूपं सिद्ध्यति यदि न आगच्छति तर्हि किं हनुते इत्येव भवेत् परन्तु मोनुस्वारः इति सूत्रेण अनुस्वारः भवति किं हनुते इति रूपम् अस्माकं सिद्ध्यति समीचीनम् अत्र अर्थः कः अपनयति इत्यर्थः हनुते इत्यस्य अपनयति अपनयति इत्यस्य अपनयनं to hide to hide नैव अपनयति to take off to take back or
to take. Apanayanam, apasaranam, apasaranam, apanayanam. Idanim vastram apanayati. Idanim vastram achadayati. Anantaram vastram apanayati. Tata. To take back. Yes. Anantaram. Adyantau takitau. Abudva etat sutram purvam na agatam. Kila? Adyantau takitau. Titkitau yasyoktau tasya kramad adyanta avayavau staha. Iti uktam. Tit, kit. Takara it pratyaha. Evam kakara it pratyaha. Yasya uchyate. Yasya shabdasya. Takara it pratyaha agacchati iti uchyate. Athava kakara it pratyaha iti agacchati iti uchyate. Tarhi tau tasya kramat adyanta avayavau staha. Takaraha iti it bhavati. Idanim ekam udaharanam udayami. Gamudatuhu vartate. Langlakare kim bhavati. Langlakare tat Atukupu ang num vayayepi iti vartate. Atu kupu ang num iti vartate. Atu iti. Atiti agacchati iti yadi uchyate. Atititra takara hait. Evancha takara it pratyaha nama at pratyaha. At pratyaha kutra agacchati. Shabdasya adivage agacchati. Kakara it pratyaha ak agacchati iti yadi uchyate tarhi kakara it pratyaha shabdasya ante agacchati iti idam sutram kathayati tavadeva. Natam va idanim ataha kim bhavati idanim agacchatu agacchatam agachan iti rupam siddhyati. Agacchatu ityatra at agacchati iti uchyate tit pratyaha ataha adav eva agacchate agacchati iti rupam siddhyati. Langlakara rupam siddhyati. Abhavat abhavat. Tit pratyayena saha agamaha agamaha adau bhavati. Takara it pratyaha iti bhavati tarhi adyavayavatvena agacchati. Kakara it pratyaha iti bhavati tarhi antyavayavatvena saha agacchati iti vartate. Prayaha ktavatu kta pratyaya. Evam kakara it pratyaha ktavatu evam ak pratyaha iti uchyate sarvatra. Akityatra sarvatra kim bhavati kakara it bhavati tasya lopaha iti tasya lopopi bhavati. Nadrishyate kakara kutrapi tasya lopaha bhavati gacchati tavadeva. Parantu tatra ktavatu chutu iti vartate. Pratyayadyo chavarga tavargau tad anyat chutu iti. Takara it pratyaha tatra takarasya itvam vartate. Chutu iti bhavati. Tad pratyayasya adibhavena adibhage agacchati iti taduchyate tad anyat mastu. Idanim kakara it pratyaha bhavaha santi. Bhava pratyaya santi. Kakara it pratyaha kit pratyaha iti uchyate. Ataha kiticha iti sutrameva vartate. Kiticha iti tatra taddita prakarane bhavaha pratyayaha uchyante tatra. Mama prashnaha tatra yadi etat sutram tit kit mit etc. Tani those rules are similar for tadhita pratyayas, kridanta pratyayas everywhere. Sarvam, everywhere. So if it is kit here, it will be kit there. Yes. If it is the pratyaya is tit, then it comes to the front of that word. If it is a kit pratyaya, then it comes to after that word, in the end of that word. Okay.
अतः एतत् क्यों कुतः उक्तं नाम उत्तरस्मिन् सूत्रे कुक् टुक् शरी इति सूत्रं वर्तते। तत्र णोः कुक् टुक् शरी इति उत्तरत्र उच्यते, तत्र विकल्पेन आगच्छति इति उच्यते। तत्र पुनः टकार इत् प्रत्ययः ककार इत् प्रत्ययः तत्र विहितो वर्तते। अतः तस्य कुत्र आगमनम् इति विचारः अनन्तरं विचारः भवति इति दृष्ट्या पूर्वमेव तथा इदानीम् उक्तम् अस्माभिः। ओके, हरि ओम्। ಒಂದು ನಿಮಿಷ ಮಾಡ್ತೀನಿ ಸಂದೀಪ್ ಈಗ. ಓಕೆ, ಕ್ಲಾಸ್ ಮಾಡ್ತಾ ಇದ್ದೀನಿ. इदानीं तुक् प्रत्ययः उत्तरत्र उच्यते, दुट् प्रत्ययः उच्यते सर्वत्रापि। इदानीं पुनः विचारयामः तत् नकारण कारयोः क्रमेण कुक् टुक् आगमौ स्तः वा शरिपरे इत्यर्थः। नकार नकारयोः ज्ञातं वा? इदानीं णोः इत्यस्य अर्थः कः? न क क ग ग ङ टा टा डा डा न इति णोः इति अर्थात् षष्ठी विभक्ति मध्ये वर्तते। एवञ्च नकार नकारयोः शरिपरे शर्वर्णः यदि परे भवति तर्हि शर् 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 शर्वर्णः यदि परे भवति तर्हि किं भवति? कुक् टुक् आगमौ स्तः। नकारस्य कुक् आगमः नकारस्य टुक् आगमः आगच्छति। कदा कथम् आगच्छति? विकल्पेन आगच्छति। कदा आगच्छति? शर्वर्णे परे इति अत्र लिखितम्। एवञ्च किं भवति? चयः द्वितीयाः शरि पौष्करसादेः इति वाच्यं तत् वार्तिककारः वदति। इदानीं वार्तिककारः अत्र किं वदति? तत्रैव यदि चयुवर्णाः भवन्ति, चयु नाम किं? कपचटत चटतौ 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 कपयु इति वर्तते। चटतौ आरभ्य च ट त क प एतेषां वर्णानां चयुवर्णानां पुनः स्वस्ववर्ग द्वितीयवर्णाः भवन्ति। परन्तु एतेन साकं द्वितीयवर्णाः अपि तत्तद्वर्गस्थ द्वितीयवर्णाः अपि भवन्ति। अतः किम् आगच्छति इति अत्र लिखितं। प्राङ् प्राङ् षष्ठः इति वर्तते। किं वर्तते? प्राङ् षष्ठः इति वर्तते। अत्र किं वर्तते? प्राङ् इति वर्तते। किं सूत्रम् एतत्? कुत्रापि न लिखितम्। णो कुक् टुक् शरि इदु अन्यत् सूत्रमासीत्, तद् न लिखितम् अत्र। तत्र प्रायः द्वितीयस्य सदस्य प्रथमसदस्याम् आगच्छति वा? तत्र किं वदन्ति? इदानीं चयुवर्णानां कृते किं भवति इति उच्यते। द्वितीयवर्णाः अपि आगमिष्यन्ति इति लिखितं। प्रथमवर्णस्य द्वितीयवर्णः आगच्छति। इदानीं क इति स्थिते तस्य खकारोपि आगच्छति इति। शरी पौष्करसादेः इति वाच्यं पुष्करसादिः। इदानीं अत्र एवं रूपं कथं सिद्ध्यति इति उच्यते। इदानीं
इदानीं किं वर्तते इदानीं अत्र पश्यामः इदानीं णोः कुक् टिक् शरि इति उक्तम् इदानीं प्राङ् इति वर्तते ज्ञातं वा प्राङ् षष्ठः इति वर्तते षष्ठः इत्यत्र शकारः वर्तते तदस्माभिः किमुच्यते षण्मुखशकारः इति उच्यते ज्ञातं वा सः शकारः शर्वर्णे अन्तर्भूतः श श सर् इत्यत्र शर्वर्णे षष्ठः इत्यत्र विद्यमानः शकारः अन्तर्भूतः एवञ्च शर् परे वर्तते प्राङ् इत्यत्र क ख ग ग ङ वर्तते अतः किम् उक्तम् इदानीं कुक् आगच्छति इति उक्तम् कुक् इत्यत्र ककार इत् प्रत्ययः अयं प्रत्ययः एवञ्च कुक् इत्यत्र किं भवति कुक् प्रत्ययः आगतः प्राङ् शब्दस्य कुक् प्रत्ययः आगतः कुक् प्रत्ययः कुत्र आगच्छति इति अस्माकं जिज्ञासा सञ्जाता अतः आद्यन्तौ टकितौ इत्यस्मिन् सूत्रे यदि ककार इत् प्रत्ययः आगच्छति तर्हि अन्ते आगच्छति इति उक्तम् एवञ्च प्राङ् कु षष्ठः इति अभूत् नैव कुक् प्रत्ययः उक्तः एवञ्चेत् कुक् प्रत्ययः इत्यत्र कुकु इत्यत्र ककारः इत् वर्तते तस्य लोपः इति लोपः कु इत्यत्र उकारः वर्तते उच्चारणार्थः उकारः तदपि गच्छति अतः क इत्येव आगच्छति प्राङ्क् षष्ठः इति रूपं सिद्धम् अनन्तरं तक्षणमेव किमुक्तम् अतः चयुवर्णः वर्तते ककारः अतः चयु चटतौ कपै इत्यत्र ककारः अल्पप्राणककारः वर्तते किल सः चैवर्णः भवति अतः तस्य ककारस्य द्वितीय वर्णः आगच्छति क ख इत्येव आगच्छति अतः किम् अभूत् प्राङ् क षष्ठः प्राङ् ख षष्ठः इति रूपं सिद्धम् इति लिखितं तत्र ज्ञातं वा प्राङ् क षष्ठः प्राङ् षष्ठः इति अभूत् इदानीं शरी पौष्करसादेः प्राङ् अर्थः कः प्राङ् अर्थः कः प्राङ् प्राक् दिक् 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 प्राक् अर्थः कः षष्ठः इत्यस्य अर्थः कः भोः षट्वर्णे विद्यमानः षष्ठस्थाने विद्यमानः षष्ठः अयं षष्ठः पाठः अयं पञ्चमः पाठः ज्ञातं वा चतुर्थः पञ्चमः षष्ठः पाठः प्राङ् दिशि विद्यमानः षष्ठः जनः यः वर्तते सः प्राङ् षष्ठः भवति ज्ञातं वा न ज्ञातं वा प्राक् नाम दिक् भोः प्राक् दिशि दिक् दिक् नाम किम् side or direction yes कुमुदाक्षः इदानीं प्राक् दिशि वर्तते तेषु बहवः जनाः वर्तन्ते तेषु मध्ये षष्ठस्थाने वर्तते अयं कुमुदाक्षः अतः सः प्राक् षष्ठः वर्तते तावदेव प्राक् दिशु यदि 10 जनाः भवन्ति तर्हि षष्ठः कः प्राक् दिशि विद्यमानेषु षष्ठः कः प्राङ् षष्ठः वर्तते कुमुदाक्षः ज्ञातं वा प्रतीच्यां नास्ति प्राङ् विषये इदानीं प्राक् षष्ठः सः कुमुदाक्षः अर्थज्ञानम् अभूत् वा Yes. अनन्तरं किम् उच्यते इदानीम् अस्माभिः प्राङ् षष्ठः कस्य इदानीं किम् आगच्छति
षष्ठः इति वर्तते किल अत्र वास्तः इति उक्तम् अस्माभिः कुक् आगमः इदानीं विकल्पेन आगच्छति इति उक्तम् एवञ्च प्राङ् षष्ठः इति अन्यद् रूपं सिद्ध्यति अस्माकं रूपद्वयं सिद्धम् इदानीम् अनन्तरं प्राङ् षष्ठः इत्यत्र चयः द्वितीयाः शरि पौष्करसादेः इति वाच्यम् इति लिखितं किल पौष्करसादि गणः वर्तते अथवा पुष्करसाद इति कश्चन आचार्यः तन्मते एव द्वितीयः वर्णः आगच्छति अन्यथा किम् आगच्छति प्रथमः वर्णः एव तथैव तिष्ठति एवञ्च प्राङ् षष्ठः इति अभूत् कु प्लस् शु तयोः मेलने किं भवतिक्षा इति अक्षरं भवति कुषु क्ष भवति अतः प्राङ्क्षष्टः इति लिखितं तत्र ज्ञातं वा इदानीम् अन्न वदति तद् वदतु कथम् इति अहं तदनन्तरं वर्गस्य अनन्तरं वदामि भवतु अन्यथा अहमेव एकवारं पुनः वदामि ओके अतः नैव समीचीनज्ञानार्थं प्राङ् इति वर्तते णोः कुक्टुकौ शरि इति सूत्रं हरि ओं हेळो पाठ ಆಗ್ತಾ ಇದೆ णोः कुक्टुक् शरि इति सूत्रम् अतः ञकारः कुत्र वर्तते प्राङ् इत्यत्र ञकारः वर्तते तस्य शर्वर्णः षष्ठः इत्यत्र शकारः शर्वर्णः अतः नकारस्य शर्वर्णः परे वर्तते अतः अनेन सूत्रेण किम् आगच्छति कुक् आगच्छति कुक् इति प्रत्यये ककारः इत् भवति अतः आद्यन्तौ टकितौ इति सूत्रेण प्राङ् शब्दस्य अन्ते कुक् प्रत्ययः आगच्छति इति अस्माकं ज्ञायते कुक् प्रत्यये पुनः ककारः इत् तस्य इतो लोपः तस्य लोपः इति सूत्रेण तस्य इतः लोपः स्यात् इति वर्तते अतः ककारः गच्छति कु इति अवशिष्यते कु इत्यत्र उकारः उच्चारणार्थः सोपि तपि इत् भवति गच्छति क इत्येव आगच्छति अतः प्राङ् क षष्ठः इति रूपम् एकं रूपं सिद्धम् यदि प्राङ् क षष्ठः इति भवति तर्हि किमुक्तम् अयं चैवर्णः भवति ककारः चैवर्णस्य द्वितीयवर्णः आगच्छति पुष्करसादिगणे पठितत्वात् इति दृष्ट्या केचन एवं वदन्ति अतः किं भवति प्राङ् ख षष्ठः इति महाप्राणककारः आगच्छति एवञ्च प्राङ् ख षष्ठः इति रूपं सिद्धम् अनन्तरं किम् उच्यते अस्माभिः यदि कुक् विकल्पेन आगच्छति इति उक्तम् अत्र णोः कुक्टुक् शरि इत्यत्र कुक्टुक् शरि वास्तः इति उक्तम् अतः विकल्पेन आगच्छति यदि न आगच्छति तर्हि प्राङ् षष्ठः इत्येव तिष्ठति अनन्तरं पुनः किम् उच्यते प्राङ् क षष्ठः इत्यत्र महाप्राणककारोऽपि विकल्पेन आगच्छति इति दृष्ट्या प्राङ् क षष्ठः कु प्लस् शाक्षा भवति संयुक्ताक्षरः क प्लस् शाक्षा भवति अतः प्राङ् षष्ठः इति अत्र लिखितं वर्तते एवञ्च प्राङ् ख षष्ठः प्राङ् षष्ठः प्राङ् षष्ठः इति रूपत्रयम् अस्माकम् उपलब्धम् ज्ञातं वा अनन्तरम् एकम् उदाहरणम् अस्माभिः अत्र चिन्तितम् अन्यद् उदाहरणं किं सुगुणुट् षष्ठः इति वर्तते सुगुणुट् षष्ठः इदानीं कुक् टुक् आगच्छति इति उक्तं सुगुण् इति टाटा डाडा न इति वर्तते अन्ते
तस्य पुनः किमुक्तं नणोः इति नकारस्य नकारस्य च इति उक्तम् अतः सुगुण् इत्यत्र नकारः वर्तते नकारस्य परे किम् आगच्छति टुक् आगच्छति टुक् इत्यत्रापि ककारः इत् अतः अन्ते आगच्छति केन सूत्रेण अन्त आगच्छति आद्यन्तौ टकितौ इति सूत्रेण अन्ते आगच्छति अनन्तरं सुगुणुट् षष्ठः इति रूपं वर्तते षष्ठः इत्यत्र शकारः वर्तते सः शर्मध्ये अन्तर्भूतः तत् पूर्वमेव अस्माभिः उक्तम् एवञ्च सुगुणुट् षष्ठः इति अभूत् तस्य इदानीं यद्यपि ठु इति वर्तते किल सः द्वितीयः वर्णः एव वर्तते ट ठ पूर्वं किम् अभूत् क इति प्रथमः वर्णः आसीत् द्वितीयः वर्णः आगतः इदानीं द्वितीयः वर्णः एव वर्तते द्वितीयः वर्णः नास्ति अत्र सुगुणुट्टु इति अल्पप्राणवर्णः आसीत् टुक् प्रत्ययः तस्य द्वितीयः वर्णः कः भवति महाप्राणः अतः सुगुणुट्टु इति अस्माभिः लिखितम् आरम्भे किं वक्तव्यं सुगुणुट्टु इति वक्तव्यम् अल्पप्राणटकारः इदानीं किम् अवगतम् अल्पप्राणस्य द्वितीयवर्णः ठु इति आगतं ट ठ ड ढ न अतः ठकारः आगतः सुगुणुठु षष्ठः यदि विकल्पः इति उक्तम् अतः यदि न आगच्छति सुगुणुटु षष्ठः इति रूपम् अनन्तरं किम् आगच्छति सुगुण् षष्ठः इति रूपम् अन्यत् सिद्ध्यति कुतः सिद्ध्यति यदि तदेव न आगच्छति तर्हि सुगुण् षष्ठः इति रूपं सिद्ध्यति यतः टुक् विकल्पेन उक्तं किल अतः टकारः यदि न आगच्छति सुगुण् षष्ठः इति तथैव तिष्ठति ज्ञातं वा न सुगुणु षष्ठः इति पूर्वम् आसीत् यदि किमपि न आगच्छति तर्हि सुगुण् षष्ठः इति तदैव तिष्ठति यदि टुक् आगच्छति तर्हि सुगुणुट् षष्ठः इति आगच्छति टकारस्य चैवर्णत्वात् द्वितीयाक्षरः यदि भवति सुगुणुट्ठु षष्ठः इति रूपं सिद्ध्यति एवञ्च रूपत्रयं सिद्ध्यति सुगुण् षष्ठः सुगुणुट् षष्ठः सुगुणुट् षष्ठः इति रूपं सिद्ध्यति सुगुणुट् षष्ठः सुगुणुट् षष्ठः इति रूपम् अस्माकम् उपलभ्यते इदानीम् अस्य अर्थः कः इति अण्णा नैव पृच्छति कुतः अस्य अर्थः कः सुगुण शोभनः गुणः यस्मिन् वर्तते सः सुगुणः भवति ज्ञातं वा एवञ्च सुगुणेषु मध्ये अयं षष्ठस्थाने वर्तते अतः सुगुण षष्ठः सः तावदेव अभूद्वा सुगुण षष्ठः अनन्तरं पुनः अग्रे गच्छामि ढस्सी धुटु इति वर्तते ढस्सी धुटु डः ढः डः डु डः डु डौ डः इति शब्दस्य रूपं ज्ञातं वा ड डौ डः अतः डः इति पंचमी विभक्तिः डः इति डः इति पंचमी विभक्तिः अतः किं सिद्ध्यति अस्माकं डात् परस्य इति वृत्तिः अत्र लिखिता कथं लिखिता अन्ना वदतु डः इति यदि पंचमी भवति तर्हि डात् परस्य इति कथं लिखितं तस्मात् इत्युत्तरस्य समीचीनं तस्मात् इत्युत्तरस्य इति सूत्रेण पंचमी निर्देशेन विधीयमानं कार्यं
वर्णान्तरेण परस्य इति बोध्यम् इति तस्मादित्युत्तरस्य इति सूत्रे लिखितम्। अतः डः इत्यस्य डात् परस्य इत्यर्थः। डकारात् परस्य इति अर्थः। अनन्तरं दुट् वा स्यात्, धुट् इति आगच्छति। धुट् इत्यत्र टकारः इत् वर्तते। एतत् कुतः उक्तम्? अस्माभिः आद्यन्तौ टिकितौ इति सूत्रम् उक्तं। तत्र कित् प्रत्ययः टित् प्रत्ययः इति उक्तं। टित् प्रत्ययस्य अस्माभिः उदाहरणं न दत्तम्। इदानीम् उदाहरणं दीयते, तावदेव। अतः किं भवति? षड् सन्तः इति वर्तते। यद्यपि षट् इति भवति, डकारस्य षट् इति भवति, षट् सन्तः इति अभूत्। षड् इति पूर्वमासीत्। किमासीत्? षड् सन्तः इति पूर्वमासीत्। पूर्वम् आरम्भे रूपं कथं वर्तते? षड् सन्तः। डकारात् परे सन्तः इति सकारः वर्तते। अतः सस्य किम् आगच्छति? सकारस्य दुट् प्रत्ययः उक्तः। धुट् इत्यत्र टकारः इति, उकारः उच्चारणार्थः गच्छति। धू इति महाप्राणदकारः आगच्छति। कस्य आगच्छति? सस्य इति उक्तं। सा अयन्तु प्रत्ययः टकार इत् प्रत्ययः। अतः सकारस्य आदिभागे आगच्छति। केन सूत्रेण? आद्यन्तौ टकितौ इति सूत्रोक्तक्रमेण। एवञ्च षड् धु सन्तः इति अभूत्। ज्ञातं वा न? षड् धु सन्तः इति सम्पन्नम्। अनन्तरं किं भवति? धकारस्य चर्त्वम् आगच्छति। खरि च इति सूत्रं वर्तते। इत्यस्मिन् सूत्रे खर्वर्णे परे तस्य चर्त्वम् आगच्छति। यदि चर्त्वम् आगच्छति तर्हि चटतव् इति आगच्छति। धकारस्य तकारः आगच्छति। तकारः यदि आगच्छति तर्हि षड् तु सन्तः इति रूपं सिद्ध्यति। षट् एवं न, तस्य धकारस्य चर्त्वेन तकारः आगतः। एवञ्च यदि तकारः परे भवति तर्हि किं भवति? पुनः डकारस्य पुनः चर्त्वम् आगच्छति, खरिच इति सूत्रेण। अनन्तरं किं भवति? डकारस्य टकारः आगतः। अतः षट् तु सन्तः इति रूपम् एकं सिद्धम्। षट् तु सन्तः इति रूपं सिद्धम्। अनन्तरं किम् आगच्छति? एतत् सर्वं विकल्पेन उक्तम्। महाप्राणधक धुट् प्रत्ययः विकल्पः इति उक्तम्। अतः षड् सन्तः इति आसीत्, अत्र धुट् न आगच्छति यदि, तर्हि षड् इत्यत्र डकारस्य चर्त्वे आगते सति षट् सन्तः इति रूपं सिद्ध्यति। षट् सन्तः। मम प्रश्नः अस्ति। वदतु। तत्र पूर्वस्मिन् सूत्रे प्राङ् योगः षष्ठः, तत्र कुक् प्रत्यय आगच्छति, तेन कित् प्रत्यय इति अन्ते योजयित्वा प्राङ् षष्ठः अभूत्। तत् समीचीनं। परन्तु अत्र धुत् चित् प्रत्ययः आरम्भे प्रयुक्तं भवितुमर्हति। परन्तु आरम्भे कस्य पदस्य आरम्भे? सन्तः पदस्य आरम्भे। तदेव मया उक्तम्। अत्र धुट् प्रत्ययः कस्य उक्तः? सस्य, सकारस्य। एवञ्च सकारस्य धुट् प्रत्ययः नाम आदिभागे आगच्छति। प्राङ् शब्दस्य न उक्तम् अथवा षट् शब्दस्य न उक्तम्। अत्र धुट् प्रत्ययः कस्य उक्तं? सकारस्य। कथं जानीमः? दः सि धुत् तत्र वर्तते किल, सि इति वर्तते। धुट् प्रत्ययः सस्य सकारस्य इति उक्तम्। अत्र
अहं चिन्तितवती पूर्वस्मिन् पदे आगन्तुम् अर्हति। नैव नैव न? नैव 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 तव इदानीम् अहं वदामि इदानीं तव प्रश्नः एवं भवेत् ज्ञातं वा किमिति भवेत् ढस्सी दुटु इति वर्तते ढस्सी दुटु इत्यत्र सकारे परे किं सकारे परे धुट् आगच्छति इति वक्तव्यं किल सी इति वर्तते किल सी इत्यस्य सप्तमी विभक्तिः तस्मिन् इति निर्दिश्ये पूर्वस्य इति उक्तम् परन्तु तत्र षष्ठीविभक्त्यं पदं नास्ति तेन न जानामि कुत्र स्थानं न जानामि तत्र दत् परस्य सस्य धूत् वा धुट् वा इति लिखितम् अतः सस्य एवं सकारे परे इति नाम सी धुटु इति वर्तते सकारस्यैव धुट् उक्तम् अत्र न सकारे परे यद्यपि प्रायः एवमपि भवितुम् अर्हति सी इति वर्तते सी इति सप्तमीविभक्तेन निर्देशः वर्तते सकारे परे इति अर्थज्ञानं भवति परन्तु अत्र षष्ट्यर्थः गृहीतः सप्तम्याः षष्ट्यर्थः गृहीतः अतः सस्य इति तत्र लिखितम् अस्तु अवगतम् अभूत् वा षष्ठन्तः अनन्तरं नश्च इति वर्तते नान्तात् परस्य सस्य दुड् वा स्यात् सन्सः ज्ञातं वा इदानीम् अत्र पश्यतु इदानीं अत्रापि पुनः अत्रापि पुनः नश्च इति सूत्रेपि सस्य इति सकारस्य एव इति लिखितम् अत्रापि पुनः ज्ञातं वा अतः डस्सी दुटु इति सूत्रे तथैव अर्थः सकारस्य इत्येव लिखित्वा तत्र षष्ठी विभक्त्यर्थे सप्तमी निर्देशः तत्र कृतः अन्यत् पुस्तकं वर्तते मम तस्मिन् पुस्तके एतत् नास्ति परन्तु ये अन्यत् सिद्धान्तकौमुदी इति वर्तते किल तत्र लिख्यते एतत् सी इति भवति तत् सप्तमीविभक्ति इति नार्थः किन्तु षष्ठीविभक्तिरेव षष्ठीविभक्त्यर्थे तादृशप्रयोगः कृतः इति लिखितं स्यात् तत्र तत् अत्रापि तदेव तथैव लिखितं किमिति लिखितम् अत्र किं लिखितं नश्च नान्तात् परस्य नकारान्तात् शब्दात् परस्य सकारस्य पुनः दुट् भवति एवञ्च सन् इति वर्तते नान्तः अयं सन् शब्दः तत्परः किं वर्तते सकारः वर्तते तस्य मध्ये किम् आगच्छति इदानीं दुट् आगच्छति दुट् यत्र डकारः आगच्छति उकारः आगच्छति धु इति केवलम् उपयुज्यते दकारस्य यदि चर्त्वम् आगच्छति तर्हि सन्सः इति आगच्छति अनन्तरं किम् न यदि आगच्छति तर्हि सन्सः इति रूपं सिद्ध्यति तावदेव हरे नमः।
इदानीम् अन्यतु संचम्बुः इति भवति, तत् समीचीनं भवति। संचम्बुः इति षष्ठोटि इत्यादि समेषां सूत्राणाम् आगच्छति। संचम्बुः तत् समीचीनं भवति। श्वः कथयामः। 1:30 अभूत् इदानीं। वदतु, अन्न वदतु। Monday वा? इदानीम् अद्य शुक्रवासरः, अहं शनिवार अद्य 22nd वा? आम्। 22nd अद्य, श्वः 23rd, 24, 25th मध्ये अस्मि अहम्। अद्य अस्मि। 25th रात्रि मध्ये अहं मङ्गलूरुनगरं प्रति गच्छामि। 25th तः अनन्तरम् अहं 30th मध्ये पुनः आगमिष्यामि। तावत्पर्यन्तं मङ्गलूरुनगरे भविष्यामि। तत्रैव अयं विज्ञानगोस्वामी, भक्तिविज्ञानगोस्वामी अपि तत्र आगच्छति इदानीं 29th मध्ये। तत्र उद्घाटनप्रसङ्गे सोपि अतिथिरूपेण मया आहूतः। सोपि आगच्छति। सः तच्छिष्यः आञ्जनेयः इति वर्तते। इत्युक्ते समीचीनं। सोमवासरे वर्गः भविष्यति। तदनन्तरम् एकसप्ताह न भविष्यति। पश्यतु कदा भवति इति। 31st किं भवति? 30 किं भवति? 30 Saturday। एवं न भवति। 31st भानुवासरः न भवति। प्रथमं 1st November Monday। 32nd वर्तते वा? नास्ति भवतु। 1st November Monday। So next Monday 25th we do, and तदनन्तरं 1st November। समीचीनम्। अद्य सायं गीता क्लास् भवति वा? भवति किल? अद्य शुक्रवासरः किल? अद्य सायं भवितुम् अर्हति। बहूनि दिनानि सञ्जातानि, न कृतम्। अद्य सायं कुर्मः। अस्तु। तद् गोपीगीतस्य एवं तस्याः अपि। अहम् आगन्तुं न शक्नोमि, परन्तु तत्र न आगच्छति। कुतः? अन्यत् कार्यं। मम अन्यः वर्गः अस्ति। अन्यः? भवती एव पाठं करोति वा? न, अद्य अहं पठामि। ओके। नैव, अन्यः वर्गः नाम पाठं शृणोति वा कथयति वा? शृणोमि। कः करोति पाठं? तत्र तिरुपति मध्ये तिरुपतितः पाठः। कः पाठः भवति? मनुस्क्रिप्टोलॉजी। मातृकापाठः। मातृकापाठः। किञ्चित् वदतु। किमपि न जानामि। तत्र वयं ब्राह्मीलिपि, शारदालिपि पठामः किञ्चित्। समीचीनम्, अत्यन्तं समीचीनं। फैन्। कुमुदाक्षः कुत्र वर्तते? अहं कुमुदाक्षः अर्थज्ञानम् अभूत् वा? इदानीम् अण्णा वदति। ओके, हरये नमः। धन्यवादः। अस्तु, अहं स्क्रीन् शेरिङ्ग् करिष्यामि वा? किञ्चित् तत्र समयः अस्ति वा महोदय? No, not yet. Same. One moment. इदानीम् अस्ति? Yeah. Astu. So today we have studied 80 to 87. So this 80 sutra is where? 81. 81. One moment.
Previously, we have studied Mo Anuswaraha, is very simple sutra which explains the rule of Anuswara. Anuswara rule is very simple, but here is some extra rules for Anuswara. For Anuswara, Mo, Raji, Samaha, Kvau. What does it mean? This is a very small sutra only for one particular word. If we, let's see if there is English translation, no English translation. So it is when we add some upasargaha plus rat pratipadikam, some yogaha rat, makaraha, anuswaraha nabhavati. Makara will not be turned into anuswara. So it will be some rat. Nothing will be changed for this word. It is only for this word. Only for some upasarga plus rat pratipadikam. Samrat eva bhavishyati. Nothing special, only this. So next sutra, 82. Is it 82? One moment. Yeah. He ma pareva. He ma pareva. Hema pareva is very interesting because Hema pareva na parenaha. It is about the rules. If after hakara comes makara, for example, the word hmalayati. Hmalayati. Here we see hmala. Where is it? Where is it? Hmalayati, atrasti. Hmalayati. And the previous word is also with makara. Kim yogaha hmalayati. Only for this, not only for this word, but for the such words. So kim will not, may not. It has option. It may come to anuswara, may not come. It may stay as makara or it may come to anuswara. Kim hmalayati or kim hmalayati, same. It is for those words which start with he following by makara. And similar rule in the Vartikakara Atra Vadati, same rule for the words which starts with hakara following ya, va, la. For example, such words as hyaha, such words as hvalayati, or such words as hladayati. And if such words happens and previous word is kim or ending with makara, this makara will come with anunasika in comparison into which word it will be joined. So it will be ki. Yeah, I don't know how to pronounce it. If you can, you can try. Ki. Ki hyaha or kim hyaha. Kiv hvalayati or kim become friends. or kil hvalayati na janami hladayati. So it is very specific. We do not actually meet these words in Srimad Bhagavatam or in Bhagavad Gita after all, because it will be this in BBT transcription. Only this we will meet, but it happens. It is if when we see in the sutra va, it means optional. So it is optional. You see here va. And here Vartikakara. So it is option. Okay. So both options are good. Okay. Na parenaha, it is the same. When it is nakaraha and hakara plus nakaraha.
Napare hakare means napare hakare. Hakare pare naha agachati. Hnu. H plus n, hnu. Hnute. Hnute means apanayati. Acharya Uktavan. Apanayati. Hnute. For example, same as here, he plus me, he plus ya, he plus v. So same rule works for the ne. Hnute, kim hnute, we can say kin hnute or kim hnute. So these are all the same. So if after hakara comes ma, ya, va, la, na, the previous kim may change to the comparative, to the relative letter. Now what we studied next, Adiantao Takitao. This is not exactly the sutra for the Sandhi Prakaranam, but this is sutra from, if you can see, this is the first chapter of Panini Ashtadhyayi. And we are studying 8th chapter of Panini Ashtadhyayi. So this sutra is, it is pointing out the rule, overall rule. So what does it mean? Actually, when we study Panini grammar, there we will see some strange suffixes which are not work fully. For example, when we say pat plus ktavatu pratyaya, it will be not pat ktavatavan. We will see only patitavan. So ktavatu pratyaya will add only vat. K will be missing. Kt will be missing. Vat will only remain. So such marking letters exist in all pratyayas or anything, of Panini grammar. So there are pratyayas which are kit. For example, ktavatu, kta pratyaya, they are kit. Kakara itself will not be used in this pratyaya, but that kakara is only to mark a specific joint rules between dhatu and pratyaya, or pratipadikam and pratyaya. The letter itself will be missing. Lopaha bhavati. But it will show some specific rule, and this rule are sharp. Kit and what is that? Kit and kit. And for example, these three main rules here, two and one more somewhere it will come next. So kit and mit. Kit pratyaya will show that the work will happen at the end of the word. Tit pratyaya will show that work will happen at the beginning of the word. And mit pratyaya will show that work will happen in the middle of the word. This is the only thing. So adya, antau, tak, it, tak, itau. So here they say that tit is adya, adau. Basically how we split it. Adya, antaha. Beginning and the end. Adi antau. Adi antau. Beginning and end. And here is a tit and kit. So tit in the beginning, kit at the end. Adya antau takitau. We can accordingly split. Adya, tit, antau, kit. This is the overall rule for such marking letters. Okay, in the following rules will be, this sutra was giving exactly to explain this next, what we have learned. Actually, not so much to explain, because first of all, they are rarely used in the in the BBT publications, and in Sanskrita Bharati. I also don't see much to use these rules, but let's explain. So ngano tuk shari means that if the first word ends with ng or na, and the following word
starts with shari, shashasar. So, You see, shari stays in the saptami vibhakti. Shari means in saptami vibhakti means is Yeah. a work in the following word. I'm not clear yet about that. You know, the rules. Ah, If it's about that Saptami, then which I need to see again. Like, it's okay, it's okay. So if it is Shashti Vibhakti, it means sthanam. Sthanam where the work itself happens. If it is Saptami, Shasti. Saptami means that these letters or whatever work is shown here should apply for the following word. For example, Krishnaha gacchati. So if it is something in the Saptami, it will be applied to gacchati. If it is in Panchami, it will be applied to Krishna. So to the previous work will happen in the previous word, and Saptami, the work, it is nimittam for work. If that nimittam or some, you know, some marker is there, nimittam, or in the following word, this work will happen. So if the following word starts with shakara, it means that sha pare asti. Shari pare. Shari pare. Here prang shashtaha. The second word starts with shakara. Shakara is sharvarnaha. That's why we say shari pare. Shari pare, what will happen? Here you see ngangoho. Ngangoho is in Shashti Vibhakti. Shashti Vibhakti means sthanam. Here we can see that sthanam means exactly where the work will happen. Work will happen. Okay. In this place, in the ngakarasya sthane, if we will add kuk or tuk pratyaya, then shari pare, there will be some changes. And one moment, shari pare, what changes will happen? I have to see. Okay, so when we, as I understood, I might be a little bit, I might not have understood that very well, but shang plus shashtaha to the prang shashtaha to the word prang, we have to add kuk pratyaya. Kuk pratyaya is kit pratyaya, kakaraha gacchati. U ucharanartham eva. Ka eva kakaraha eva prathama kakaraha eva avashishyate. Remain. So kuk pratyaha is kit pratyaha. Kit pratyaha means second kakaraha will be lost. So okay, so it is not like sometime in another kuchutu something like that. That is kawarga, but this one is only for the pronunciation. Yeah, only we. Yes, only okay. Ukara does not mean kavarga. Ukara only for pronunciation here, and the first kakara will remain. So this kakara we have to add to prang k. And because if it is kit pratyayaha, we add to the end of the word, right? Kit atra adya anto ta kito. Kit is ante. So prang yogaha kuk pratyayaha, it will be prang. With some extra rules, it will be changed to kha. And basically, when we add prang plus shashtaha, it could be also changed to the ksha, because k plus sh, ksh is the samyukta aksharam. But all three forms are okay. This is so specific, you know, rules, maybe we don't need even to memorize it, but to understand how it works, it is good to understand. So once again, shari pare, we see that the second word starts with shakara. This means shari pare. Shari pare, saptami vibhakti, means the work happens in the second word.
Nga ngoho sthane. Это стханам. Means стханам. Шашти вибхакти. Стханам нир. Шашти вибхакти стханам нирдishyate. Shashti vibhakti shows the sthanam, where the work happens. And here is exactly pratama vibhakti, what kind of work will happen. Cook pratyaha gacchati. That is a specific work which will happen. This is pratama vibhakti, shashti vibhakti, saptami vibhakti. So pratama vibhakti will Show. show the karya. Shashti is sthanam. Shashti. Okay, Shashti is with this Place. place. And saptami is nimittam. Nimittam. And if there is panchami, what it was? It means here is parasya. It means param. After that, after exactly that particular whatever is in the Panchami Vibhakti, exactly this work will happen exactly after da, for example. After. So here, okay, once again, kit pratyaya, work will happen at the end. That's why we added k to the end of the prang. Same here, no need to explain much. We don't. There is no example for one with this giving adding something at the beginning. No. Here we come next. Okay, I mean, I don't want to explain here because it is almost the same. So I want to explain here. This is about tit pratyaya. So work should happen at the beginning. So let's see what kind of work it will happen. Here, daha si dhut. Daha is Panchami Vibhakti. So immediately after dakara, si pare, si is sakara, which is in Saptami Vibhakti. So if there is a sakara, if there is a, in the beginning of the next word is sakara. That's why it is in Saptami Vibhakti. Understand? Yeah. Yes. Okay, so if the next word starts with sa and previous word ends with dha, actually shad is not shad, it is shad. Originally it is shad, yogaha santaha. What will happen? Here Vartikakara gives us sthanam. In sutra itself, you see there is no word which indicates sthanam. So we do not know where dhut will happen. But Vartikakara vadati. Here is a sthanam, sasya. Sasya means sthanam. Sthanam is here. Exactly the letter S. Letter S is the sthanam for this sutra work. So what does it mean? It is difficult, but what does it mean? So this is a sthanam. Only one letter is a sthanam. So now tit pratyaya. Dhut, Dhut pratyaya we shall add to this. To what? Now we will ask. To what we have to add? We see sthanam is sakara. Because it is tit pratyaya, the work will happen in the beginning. So it will be added takara before S. Before S, as you see here. You see? Sa shat santaha. You see that dental takara was added to the in the beginning ahead of the sakara. That is the basic rule that tit pratyaya, again takara lopaha, ukara ucharanartham, dhakaraha eva avashishyate. Because it is some extra rules are added, chartvam rules will be added. Chatva, when we, you see it is a sounded letter, dha, but because it is a not sounded letter, we add ta.
Okay, so doesn't matter this work. I just want again to show that this is dhut pratyaya, tit pratyaya. Means work will happen before sakara. Difficult, I know. It takes time. For the first time, it is impossible to understand. Nascha is the same, actually. Nascha, napada, na, if the following word, no. San, yogaha, saha. San, yogaha, saha. If the first word ends with nakara, and the second word, actually sutras are following the order. That's why sometimes we see these short sutras. Why? Because the work was related. Yeah, they are all related. So it means si pare nascha. It means san yogaha saha. So saha itself is nimittam. Saha itself is nimittam. And again dhut or whatever, I don't know. It must again add takara before s. So it is optional. Again, all these options, not all, let me see. Yeah, all of them are optional. Plus some of them are very rare. But my opinion, what we can learn here, and definitely we have to learn this marker things. It is important because we will see many Ghaing, Ting, Tavatuk, Ta, Shatra, Shanach, and so on. So many pratyayas are there, and so many marker letters in pratyayas will be there. And Acharya told that all kit pratyaya, it applies to all rule. For example, this applies to all rule. To I don't know, maybe also maybe to the full Ashtadhyayi or not, I don't know. But yeah, you will use this rule in Kridanta Prakaranam and Tadhitanta Prakaranam. So it is useful. Kridanta, Krit Pratyaha. The Pratyaha added to Dhatu. And Tadhitanta Pratyaha, the Pratyayas which are added to Pratipadikam. So this rule will apply everywhere. So if we see Kit Pratyaya means work will happen at the end of the word. Tit Pratyaya work will happen in the beginning of the word. And Mit Pratyaya in the middle of the word. This is important. Mid in the middle. Okay. Adian tahu taki tahu. It is nice, right? Astu, Prashnaha, Nasti, Chet, Samapayamaha. Okay. In the evening will be Gita. Yeah. Gita will be there, I think. I don't know. Let's see. Acharya You mentioned about studying a matter, Sanskrit matter, yeah. Yes, he told that sometimes. Actually, he told it in the previous class. Do you remember? He taught the. He taught once the chandas. Chandas. So he told sometimes, and I told him, please tell ahead because I will call them Trivikrama and Padmavati. They like this class, but I don't know if he will tell ahead or not. Say ahead, okay. And you have you cannot join today. Yes, chandas is not my favorite topic. No, of course I will join if I have time, but I mean it would be better if other people also join. Okay, thank you. Astu, dhanyawadaha. Happy Kartika Masa. Happy Kartika Masa, Punarmilama.